श्रीदत्तात्रेयकवचम्। श्रीपादः पातु मे पादौ ऊरु सिद्धासनस्थितः। पायादिगम्बरो गुह्यं नृहरिः पातु मे कटिं। नाभिं पातु जगत्सृष्टो दरं पातु दलोदरः। कृपालुः पातु हृदयं षड्भुजः पातु मे भुजौ। स्रकुण्डीशूलडमरु शङ्खचक्रधरः करान्। पातु कण्ठं कम्बुकण्ठः सुमुखः पातु मे मुखम्। जिह्वां मे वेदवाक् पातु नेत्रं मे पातु दिव्यदृक्। नासिकां पातु गन्धात्मा पातु पुण्यस्रवाः श्रुति। ललाटं पातु हंसात्मा शिरः पातु जटाधरः। कर्मेन्द्रियाणि पात्वीशः पातु ज्ञानेन्द्रियाण्यजः। सर्वान्तरोऽन्तःकरणं प्राणान् मे पातु योगिराट्। उपरिष्टादधस्ताच्च पृष्ठतः पार्श्वतोऽग्रतः। अन्तर्बहिश्च मां नित्यं नानारूपधरोऽवतु। वर्जितं कवचेनान्यात् स्थानं मे दिव्यदर्शनः। राजतः शत्रुतो हिंसात् दुष्प्रयोगादितो मतः। आधिव्याधिभयार्तिभ्यो दत्तात्रेयः सदावतु। धनधान्यगृहक्षेत्र स्त्रीपुत्रपशुकिङ्करान्। ज्ञातींश्च पातु मे नित्य मनसूयानन्दवर्धनः। बालोन्मत्तपिशाचाभो द्युनिट्सन्धिषु पातु मां। भूतभौतिकमृत्युभ्यो हरिः पातु दिगम्बरः। य एतद्दत्तकवचं सन्नह्याद्भक्तिभावितः। सर्वानर्थविनिर्मुक्तो ग्रहपीडाविवर्जितः। भूतप्रेतपिशाचाद्यैः देवैरप्यपराजितः। भुक्त्वात्र दिव्यान् भोगान् सह देहान्ते तत्पदं व्रजेत्। श्रीपादः पातु मे पादौ ऊरु सिद्धासनस्थितः। पायादिगम्बरो गुह्यं नृहरिः पातु मे कटिं। नाभिं पातु जगत्सृष्टो दरं पातु दलोदरः। कृपालुः पातु हृदयं षड्भुजः पातु मे भुजौ। स्रकुण्डीशूलडमरु शङ्खचक्रधरः करान्। पातु कण्ठं कम्बुकण्ठः सुमुखः पातु मे मुखम्। जिह्वां मे वेदवाक् पातु नेत्रं मे पातु दिव्यदृक्। नासिकां पातु गन्धात्मा पातु पुण्यस्रवाः श्रुति। ललाटं पातु हंसात्मा शिरः पातु जटाधरः। कर्मेन्द्रियाणि पात्वीशः पातु ज्ञानेन्द्रियाण्यजः। सर्वान्तरोऽन्तःकरणं प्राणान् मे पातु योगिराट्। उपरिष्टादधस्ताच्च पृष्ठतः पार्श्वतोऽग्रतः। अन्तर्बहिश्च मां नित्यं नानारूपधरोऽवतु। वर्जितं कवचेनान्यात् स्थानं मे दिव्यदर्शनः। राजतः शत्रुतो हिंसात् दुष्प्रयोगादितो मतः। आधिव्याधिभयार्तिभ्यो दत्तात्रेयः सदावतु। धनधान्यगृहक्षेत्र स्त्रीपुत्रपशुकिङ्करान्। ज्ञातींश्च पातु मे नित्यमनसूयानन्दवर्धनः। बालोन्मत्तपिशाचाभो द्युनिट्सन्धिषु पातु मां। भूतभौतिकमृत्युभ्यो हरिः पातु दिगम्बरः। य एतद्दत्तकवचं सन्नह्याद्भक्तिभावितः। सर्वानर्थविनिर्मुक्तो ग्रहपीडाविवर्जितः। भूतप्रेतपिशाचाद्यैः देवैरप्यपराजितः। भुक्त्वात्र दिव्यान् भोगान् सह देहान्ते तत्पदं व्रजेत्। श्रीपादः पातु मे पादौ ऊरु सिद्धासनस्थितः। पायादिगम्बरो गुह्यं नृहरिः पातु मे कटिं। नाभिं पातु जगत्सृष्टो दरं पातु दलोदरः। कृपालुः पातु हृदयं षड्भुजः पातु मे भुजौ। स्रकुण्डीशूलडमरु शङ्खचक्रधरः करान्। पातु कण्ठं कम्बुकण्ठः सुमुखः पातु मे मुखम्। जिह्वां मे वेदवाक् पातु नेत्रं मे पातु दिव्यदृक्। नासिकां पातु गन्धात्मा पातु पुण्यस्रवाः श्रुति। ललाटं पातु हंसात्मा शिरः पातु जटाधरः। कर्मेन्द्रियाणि पात्वीशः पातु ज्ञानेन्द्रियाण्यजः। सर्वान्तरोऽन्तःकरणं प्राणान् मे पातु योगिराट्। उपरिष्टादधस्ताच्च पृष्ठतः पार्श्वतोऽग्रतः। अन्तर्बहिश्च मां नित्यं नानारूपधरोऽवतु। वर्जितं कवचेनान्यात् स्थानं मे दिव्यदर्शनः। राजतः शत्रुतो हिंसात् दुष्प्रयोगादितो मतः। आधिव्याधिभयार्तिभ्यो दत्तात्रेयः सदावतु। धनधान्यगृहक्षेत्र स्त्रीपुत्रपशुकिङ्करान्। ज्ञातींश्च पातु मे नित्यमनसूयानन्दवर्धनः। बालोन्मत्तपिशाचाभो द्युनिट्सन्धिषु पातु मां। भूतभौतिकमृत्युभ्यो हरिः पातु दिगम्बरः। य एतद्दत्तकवचं सन्नह्याद्भक्तिभावितः। सर्वानर्थविनिर्मुक्तो ग्रहपीडाविवर्जितः। भूतप्रेतपिशाचाद्यैः देवैरप्यपराजितः। भुक्त्वात्र दिव्यान् भोगान् सह देहान्ते तत्पदं व्रजेत्। श्रीपादः पातु मे पादौ ऊरु सिद्धासनस्थितः। पायादिगम्बरो गुह्यं नृहरिः पातु मे कटिं। नाभिं पातु जगत्सृष्टो दरं पातु दलोदरः। कृपालुः पातु हृदयं षड्भुजः पातु मे भुजौ। स्रकुण्डीशूलडमरु शङ्खचक्रधरः करान्। पातु कण्ठं कम्बुकण्ठः सुमुखः पातु मे मुखम्। जिह्वां मे वेदवाक् पातु नेत्रं मे पातु दिव्यदृक्। नासिकां पातु गन्धात्मा पातु पुण्यस्रवाः श्रुति। ललाटं पातु हंसात्मा शिरः पातु जटाधरः। कर्मेन्द्रियाणि पात्वीशः पातु ज्ञानेन्द्रियाण्यजः। सर्वान्तरोऽन्तःकरणं प्राणान्मे पातु योगिराट्। उपरिष्टादधस्ताच्च पृष्ठतः पार्श्वतोऽग्रतः अन्तर्बहिश्च मां नित्यं नानारूपधरोऽवतु। वर्जितं कवचेनान्यात् स्थानं मे दिव्यदर्शनः। राजतः शत्रुतो हिंसात् दुष्प्रयोगादितो मतः। आधिव्याधिभयार्तिभ्यो दत्तात्रेयः सदावतु। धनधान्यगृहक्षेत्र स्त्रीपुत्रपशुकिङ्करान् ज्ञातीश्च पातु मे नित्य मनसूयानन्दवर्धनः। बालोन्मत्तपिशाचाभो द्युनिट्सन्धिषु पातु मां। भूतभौतिकमृत्युभ्यो हरिः पातु दिगम्बरः। य एतद्दत्तकवचं सन्नह्याद्भक्तिभावितः सर्वानर्थविनिर्मुक्तो ग्रहपीडाविवर्जितः। भूतप्रेतपिशाचाद्यैः देवैरप्यपराजितः। भुक्त्वात्र दिव्यान् भोगान् सह देहान्ते तत्पदं व्रजेत्। श्रीपादः पातु मे पादौ ऊरु सिद्धासनस्थितः। पायादिगम्बरो गुह्यं नृहरिः पातु मे कटिं। नाभिं पातु जगत्सृष्टो दरं पातु दलोदरः। कृपालुः पातु हृदयं षड्भुजः पातु मे भुजौ। स्रकुण्डीशूलडमरु शङ्खचक्रधरः करान् पातु कण्ठं कम्बुकण्ठः सुमुखः पातु मे मुखं। जिह्वां मे वेदवाक् पातु नेत्रं मे पातु दिव्यदृक्। नासिकां पातु गन्धात्मा पातु पुण्यस्रवाः श्रुति। ललाटं पातु हंसात्मा शिरः पातु जटाधरः। कर्मेन्द्रियाणि पात्वीशः पातु ज्ञानेन्द्रियाण्यजः। सर्वान्तरोऽन्तःकरणं प्राणान्मे पातु योगिराट्। उपरिष्टादधस्ताच्च पृष्ठतः पार्श्वतोऽग्रतः अन्तर्बहिश्च मां नित्यं नानारूपधरोऽवतु। वर्जितं कवचेनान्यात् स्थानं मे दिव्यदर्शनः। राजतः शत्रुतो हिंसात् दुष्प्रयोगादितो मतः। आधिव्याधिभयार्तिभ्यो दत्तात्रेयः सदावतु। धनधान्यगृहक्षेत्र स्त्रीपुत्रपशुकिङ्करान् ज्ञातीश्च पातु मे नित्य मनसूयानन्दवर्धनः। बालोन्मत्तपिशाचाभो द्युनिट्सन्धिषु पातु मां। भूतभौतिकमृत्युभ्यो हरिः पातु दिगम्बरः। य एतद्दत्तकवचं सन्नह्याद्भक्तिभावितः सर्वानर्थविनिर्मुक्तो ग्रहपीडाविवर्जितः। भूतप्रेतपिशाचाद्यैः देवैरप्यपराजितः। भुक्त्वात्र दिव्यान् भोगान् सह देहान्ते तत्पदं व्रजेत्। श्रीपादः पातु मे पादौ ऊरु सिद्धासनस्थितः। पायादिगम्बरो गुह्यं नृहरिः पातु मे कटिं। नाभिं पातु जगत्सृष्टो दरं पातु दलोदरः। कृपालुः पातु हृदयं षड्भुजः पातु मे भुजौ। स्रकुण्डीशूलडमरु शङ्खचक्रधरः करान्। पातु कण्ठं कम्बुकण्ठः सुमुखः पातु मे मुखं। जिह्वां मे वेदवाक् पातु नेत्रं मे पातु दिव्यदृक्। नासिकां पातु गन्धात्मा पातु पुण्यस्रवाः श्रुति। ललाटं पातु हंसात्मा शिरः पातु जटाधरः। कर्मेन्द्रियाणि पात्वीशः पातु ज्ञानेन्द्रियाण्यजः। सर्वान्तरोऽन्तःकरणं प्राणान् मे पातु योगिराट्। उपरिष्टादधस्ताच्च पृष्ठतः पार्श्वतोऽग्रतः। अन्तर्बहिश्च मां नित्यं नानारूपधरोऽवतु। वर्जितं कवचेनान्यात् स्थानं मे दिव्यदर्शनः। राजतः शत्रुतो हिंसात् दुष्प्रयोगादितो मतः। आधिव्याधिभयार्तिभ्यो दत्तात्रेयः सदावतु। धनधान्यगृहक्षेत्र स्त्रीपुत्रपशुकिङ्करान्। ज्ञातीश्च पातु मे नित्य मनसूयानन्दवर्धनः। बालोन्मत्तपिशाचाभो द्युनिट्सन्धिषु पातु मां। भूतभौतिकमृत्युभ्यो हरिः पातु दिगम्बरः। य एतद्दत्तकवचं सन्नह्याद्भक्तिभावितः। सर्वानर्थविनिर्मुक्तो ग्रहपीडाविवर्जितः। भूतप्रेतपिशाचाद्यैः देवैरप्यपराजितः। भुक्त्वात्र दिव्यान् भोगान् सह देहान्ते तत्पदं व्रजेत्। श्रीपादः पातु मे पादौ ऊरु सिद्धासनस्थितः। पायादिगम्बरो गुह्यं नृहरिः पातु मे कटिं। नाभिं पातु जगत्सृष्टो दरं पातु दलोदरः। कृपालुः पातु हृदयं षड्भुजः पातु मे भुजौ। स्रकुण्डीशूलडमरु शङ्खचक्रधरः करान्। पातु कण्ठं कम्बुकण्ठः सुमुखः पातु मे मुखं। जिह्वां मे वेदवाक् पातु नेत्रं मे पातु दिव्यदृक्। नासिकां पातु गन्धात्मा पातु पुण्यस्रवाः श्रुति। ललाटं पातु हंसात्मा शिरः पातु जटाधरः। कर्मेन्द्रियाणि पात्वीशः पातु ज्ञानेन्द्रियाण्यजः। सर्वान्तरोऽन्तःकरणं प्राणान् मे पातु योगिराट्। उपरिष्टादधस्ताच्च पृष्ठतः पार्श्वतोऽग्रतः। अन्तर्बहिश्च मां नित्यं नानारूपधरोऽवतु। वर्जितं कवचेनान्यात् स्थानं मे दिव्यदर्शनः। राजतः शत्रुतो हिंसात् दुष्प्रयोगादितो मतः। आधिव्याधिभयार्तिभ्यो दत्तात्रेयः सदावतु। धनधान्यगृहक्षेत्र स्त्रीपुत्रपशुकिङ्करान्। ज्ञातीश्च पातु मे नित्य मनसूयानन्दवर्धनः। बालोन्मत्तपिशाचाभो द्युनिट्सन्धिषु पातु मां। भूतभौतिकमृत्युभ्यो हरिः पातु दिगम्बरः। य एतद्दत्तकवचं सन्नह्याद्भक्तिभावितः। सर्वानर्थविनिर्मुक्तो ग्रहपीडाविवर्जितः भूतप्रेतपिशाचाद्यैः देवैरप्यपराजितः भुक्त्वात्र दिव्यान् भोगान् सह देहान्ते तत्पदं व्रजेत्। श्रीपादः पातु मे पादौ ऊरु सिद्धासनस्थितः पायादिगम्बरो गुह्यं नृहरिः पातु मे कटिं। नाभिं पातु जगत्सृष्टो दरं पातु दलोदरः कृपालुः पातु हृदयं षड्भुजः पातु मे भुजौ। स्रकुण्डीशूलडमरु शङ्खचक्रधरः करान् पातु कण्ठं कम्बुकण्ठः सुमुखः पातु मे मुखम्। जिह्वां मे वेदवाक् पातु नेत्रं मे पातु दिव्यदृक्। नासिकां पातु गन्धात्मा पातु पुण्यस्रवाः श्रुति। ललाटं पातु हंसात्मा शिरः पातु जटाधरः। कर्मेन्द्रियाणि पात्वीशः पातु ज्ञानेन्द्रियाण्यजः। सर्वान्तरोऽन्तःकरणं प्राणान् मे पातु योगिराट्। उपरिष्टादधस्ताच्च पृष्ठतः पार्श्वतोऽग्रतः अन्तर्बहिश्च मां नित्यं नानारूपधरोऽवतु। वर्जितं कवचेनान्यात् स्थानं मे दिव्यदर्शनः। राजतः शत्रुतो हिंसात् दुष्प्रयोगादितो मतः। आधिव्याधिभयार्तिभ्यो दत्तात्रेयः सदावतु। धनधान्यगृहक्षेत्र स्त्रीपुत्रपशुकिङ्करान् ज्ञातीश्च पातु मे नित्य मनसूयानन्दवर्धनः। बालोन्मत्तपिशाचाभो द्युनिट्सन्धिषु पातु मां। भूतभौतिकमृत्युभ्यो हरिः पातु दिगम्बरः। य एतद्दत्तकवचं सन्नह्याद्भक्तिभावितः सर्वानर्थविनिर्मुक्तो ग्रहपीडाविवर्जितः भूतप्रेतपिशाचाद्यैः देवैरप्यपराजितः भुक्त्वात्र दिव्यान् भोगान् सह देहान्ते तत्पदं व्रजेत्। श्रीपादः पातु मे पादौ ऊरु सिद्धासनस्थितः पायादिगम्बरो गुह्यं नृहरिः पातु मे कटिं। नाभिं पातु जगत्सृष्टो दरं पातु दलोदरः कृपालुः पातु हृदयं षड्भुजः पातु मे भुजौ। स्रकुण्डीशूलडमरु शङ्खचक्रधरः करान् पातु कण्ठं कम्बुकण्ठः सुमुखः पातु मे मुखम्। जिह्वां मे वेदवाक् पातु नेत्रं मे पातु दिव्यदृक्। नासिकां पातु गन्धात्मा पातु पुण्यस्रवाः श्रुति। ललाटं पातु हंसात्मा शिरः पातु जटाधरः। कर्मेन्द्रियाणि पात्वीशः पातु ज्ञानेन्द्रियाण्यजः। सर्वान्तरोऽन्तःकरणं प्राणान् मे पातु योगिराट्। उपरिष्टादधस्ताच्च पृष्ठतः पार्श्वतोऽग्रतः अन्तर्बहिश्च मां नित्यं नानारूपधरोऽवतु। वर्जितं कवचेनान्यात् स्थानं मे दिव्यदर्शनः। राजतः शत्रुतो हिंसात् दुष्प्रयोगादितो मतः। आधिव्याधिभयार्तिभ्यो दत्तात्रेयः सदावतु। धनधान्यगृहक्षेत्र स्त्रीपुत्रपशुकिङ्करान् ज्ञातींश्च पातु मे नित्यमनसूयानन्दवर्धनः। बालोन्मत्तपिशाचाभो द्युनिट्सन्धिषु पातु मां। भूतभौतिकमृत्युभ्यो हरिः पातु दिगम्बरः। य एतद्दत्तकवचं सन्नह्याद्भक्तिभावितः सर्वानर्थविनिर्मुक्तो ग्रहपीडाविवर्जितः। भूतप्रेतपिशाचाद्यैः देवैरप्यपराजितः। भुक्त्वात्र दिव्यान् भोगान् सह देहान्ते तत्पदं व्रजेत्। श्रीपादः पातु मे पादौ ऊरु सिद्धासनस्थितः। पायादिगम्बरो गुह्यं नृहरिः पातु मे कटिं। नाभिं पातु जगत्सृष्टो दरं पातु दलोदरः। कृपालुः पातु हृदयं षड्भुजः पातु मे भुजौ। स्रकुण्डीशूलडमरु शङ्खचक्रधरः करान् पातु कण्ठं कम्बुकण्ठः सुमुखः पातु मे मुखं। जिह्वां मे वेदवाक् पातु नेत्रं मे पातु दिव्यदृक्। नासिकां पातु गन्धात्मा पातु पुण्यस्रवाः श्रुति। ललाटं पातु हंसात्मा शिरः पातु जटाधरः। कर्मेन्द्रियाणि पात्वीशः पातु ज्ञानेन्द्रियाण्यजः। सर्वान्तरोऽन्तःकरणं प्राणान् मे पातु योगिराट्। उपरिष्टादधस्ताच्च पृष्ठतः पार्श्वतोऽग्रतः। अन्तर्बहिश्च मां नित्यं नानारूपधरोऽवतु। वर्जितं कवचेनान्यात् स्थानं मे दिव्यदर्शनः। राजतः शत्रुतो हिंसात् दुष्प्रयोगादितो मतः। आधिव्याधिभयार्तिभ्यो दत्तात्रेयः सदावतु। धनधान्यगृहक्षेत्र स्त्रीपुत्रपशुकिङ्करान् ज्ञातींश्च पातु मे नित्यमनसूयानन्दवर्धनः। बालोन्मत्तपिशाचाभो द्युनिट्सन्धिषु पातु मां। भूतभौतिकमृत्युभ्यो हरिः पातु दिगम्बरः। य एतद्दत्तकवचं सन्नह्याद्भक्तिभावितः सर्वानर्थविनिर्मुक्तो ग्रहपीडाविवर्जितः। भूतप्रेतपिशाचाद्यैः देवैरप्यपराजितः। भुक्त्वात्र दिव्यान् भोगान् सह देहान्ते तत्पदं व्रजेत्। श्रीपादः पातु मे पादौ ऊरु सिद्धासनस्थितः। पायादिगम्बरो गुह्यं नृहरिः पातु मे कटिं। नाभिं पातु जगत्सृष्टो दरं पातु दलोदरः। कृपालुः पातु हृदयं षड्भुजः पातु मे भुजौ। स्रकुण्डीशूलडमरु शङ्खचक्रधरः करान् पातु कण्ठं कम्बुकण्ठः सुमुखः पातु मे मुखं। जिह्वां मे वेदवाक् पातु नेत्रं मे पातु दिव्यदृक्। नासिकां पातु गन्धात्मा पातु पुण्यस्रवाः श्रुति। ललाटं पातु हंसात्मा शिरः पातु जटाधरः। कर्मेन्द्रियाणि पात्वीशः पातु ज्ञानेन्द्रियाण्यजः। सर्वान्तरोऽन्तःकरणं प्राणान्मे पातु योगिराट्। उपरिष्टादधस्ताच्च पृष्ठतः पार्श्वतोऽग्रतः अन्तर्बहिश्च मां नित्यं नानारूपधरोऽवतु। वर्जितं कवचेनान्यात् स्थानं मे दिव्यदर्शनः। राजतः शत्रुतो हिंसात् दुष्प्रयोगादितो मतः। आधिव्याधिभयार्तिभ्यो दत्तात्रेयः सदावतु। धनधान्यगृहक्षेत्र स्त्रीपुत्रपशुकिङ्करान् ज्ञातीश्च पातु मे नित्य मनसूयानन्दवर्धनः। बालोन्मत्तपिशाचाभो द्युनिट्सन्धिषु पातु मां। भूतभौतिकमृत्युभ्यो हरिः पातु दिगम्बरः। य एतद्दत्तकवचं सन्नह्याद्भक्तिभावितः सर्वानर्थविनिर्मुक्तो ग्रहपीडाविवर्जितः। भूतप्रेतपिशाचाद्यैः देवैरप्यपराजितः। भुक्त्वात्र दिव्यान् भोगान् सह देहान्ते तत्पदं व्रजेत्। इति श्रीवासुदेवानन्दसरस्वती विरचितं श्रीदत्तात्रेयकवचं सम्पूर्णम्।